Hare Krishna. We are learning Prahlada Stuti from Srimad Bhagavatam from the 7th canto, 9th chapter. So let us learn from Shloka 26 today. All of you repeat after me. Kva. I'm sorry, we will first say Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Kva Aham Rajaha Prabhavaha Isha Tamaha Adhike Asmin Jataha Suraitarakule Kva Tava Anukampa Na Brahmanaha Na tu Bhavasya Na vai Ramayaha Yat me Arpitaha Shirasi Padmakaraha Prasadaha. Let us see the translation. O my Lord, O Supreme, because I was born in a family full of hellish material qualities of passion and ignorance, what is my position? And what is to be said of your costless mercy, which was never offered even to Lord Brahma, Lord Shiva, or the goddess of fortune, Lakshmi? You never put your lotus hand upon their heads, but you have put it upon mine. Wonderful shloka expressed by Prahlad Maharaj. Let us learn in the prose mode, each line twice. Kwaham raja prabhava isha tamodhikesmin. Aham Rajah Prabhava Isa Tamodhikesmin. Kwaham raja prabhava isha tamodhikesmin. Jata suretarakule kva tavanukampa. Jata suretarakule kva tavanukampa. Na brahmano na tu bhavasya na vai ramayaha. Na brahmano na tu bhavasya na vai ramayaha. Yanmerpita shirasi padmakara prasadaha. Yanmerpita shirasi padmakara prasadaha.
दो लाइन। क्वाहं रज प्रभव ईश तमोधिकेऽस्मिन् जात सुरेतरकुले क्व तवानुकंपा। क्वाहं अहं रजः रजः प्रभावः ईशतमोधिकेऽस्मिन् जातः जातसुरेतरकुले तवानुकम्पा। क्वाहं रज प्रभव ईश तमोधिकेऽस्मिन् जातः सुरेतरकुले क्व तवानुकंपा। क्वाहं रजः रजः प्रभावः ईशतमोधिकेऽस्मिन् अनुकम्पा तवानुकम्पा। न ब्रह्मणो न तु भवस्य न वै रमायाः यन्मेऽर्पितशिरसि पद्मकरप्रसादः। न ब्रह्मणो नातु भवस्य न वै रमायाः यन्मेऽर्पितः शिरसि पद्मकरः प्रसादः। न ब्रह्मणो न तु भवस्य न वै रमायाः यन्मेऽर्पितशिरसि पद्मकरप्रसादः। न ब्रह्मणो न तु भवस्य न वै रमायाः यन्मेऽर्पितशिरसि पद्मकरः प्रसादाः। पूरा श्लोक। क्वाहं रज प्रभव ईश तमोधिकेऽस्मिन् जातः सुरेतरकुले क्व त्ववानुकंपा। न ब्रह्मणो न तु भवस्य न वै रमायाः यन्मेऽर्पितशिरसि पद्मकरप्रसादः। क्वाहं रजः प्रभावः ईशतमोधिकेऽस्मिन् जातसुरेतरकुले ब्राह्मणो न तु भवस्य न वै रमायाः पद्मकरः प्रसादः। One more time. क्वाहं रज प्रभव ईश तमोधिकेऽस्मिन् जातः सुरेतरकुले क्व त्ववानुकंपा। न ब्रह्मणो न तु भवस्य न वै रमाया यन्मेऽर्पितशिरसि पद्मकरप्रसादः। अहं रजः प्रभावस्मिन् तमोदीप्तस्मिन् जातसुरेरकुले तवानुकम्पा ब्रह्मणो ब्रह्मणो नातु भवस्य न वै रमायाः यन्मेऽर्पितशिरसि प्रसादः। Let us learn line by line in tune. क्वाहं रज प्रभव ईश तमोधिकेऽस्मिन् क्वाहं रजः क्वाहं रज प्रभव ईश तमोधिकेऽस्मिन् क्वाहं रजः जातः सुरेतरकुले क्व तवानुकंपा। जातः सुरेतरकुले क्व तवानुकंपा। न ब्रह्मणो न तु भवस्य न वै रमायाः ब्रह्मणो नातु भवस्य न वै रमायाः न ब्रह्मणो न तु भवस्य न वै रमायाः ब्रह्मणो नातु भवस्य न वै रमायाः
यन्मेऽर्पितः शिरसि पद्मकरप्रसादः निर्मितशिरसि पद्मकरप्रसादः यन्मेऽर्पितः शिरसि पद्मकरप्रसादः निर्मितशिरसि पद्मकरागप्रसादः दो लाइन क्वाहं रजप्रभव ईश तमोधिकेऽस्मिन् जातः सुरेतरकुले क्व त्ववानुकम्पा स्वाहं जातः क्वाहं रजप्रभव ईश तमोधिकेऽस्मिन् जातः सुरेतरकुले क्व तवानुकम्पा न ब्रह्मणो न तु भवस्य न वै रमायाः यन्मेऽर्पितः शिरसि पद्मकरप्रसादः न ब्रह्मणो न तु भवस्य न वै रमायाः यन्मेऽर्पितः शिरसि पद्मकरप्रसादः ब्रह्मणो न तु पूरा श्लोक क्वाहं रजप्रभव ईश तमोधिकेऽस्मिन् जातः सुरेतरकुले क्व तवानुकम्पा न ब्रह्मणो न तु भवस्य न वै रमायाः यन्मेऽर्पितः शिरसि पद्मकरप्रसादः One more time. क्वाहं रजप्रभव ईश तमोधिकेऽस्मिन् जातः सुरेतरकुले क्व तवानुकम्पा न ब्रह्मणो न तु भवस्य न वै रमायाः यन्मेऽर्पितः शिरसि पद्मकरप्रसादः स्वाहं रजः Once I will chant, only listen. Text 26. क्वाहं रजप्रभव ईश तमोधिकेऽस्मिन् जातः सुरेतरकुले क्व तवानुकम्पा न ब्रह्मणो न तु भवस्य न वै रमायाः यन्मेऽर्पितः शिरसि पद्मकरप्रसादः. All of you repeat after me. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare.